कुन्देन्दुतुषारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा निःशेषजाड्यापहा यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्य अखिलशक्तिधरः स्वधाम्ना अन्यांश्च हस्तचरणश्रवणस्त्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। Read the Strilinga Shabda. What page, Ram Prabhu? Strilinga. Oh, Strilinga. Just so. Strilinga Shabda. Akaranta, page number 6. Okay, Prabhu. That's all. Rama Shabda, पढ़ो। Oh, that's all. Page 6. Akarantah Strilinga Rama Shabdaha. Rama, Rame, Ramaha. Not Rama, Rama. Rama. It's feminine gender. It's not Rama. Ram. Rama. Ramam. Rame. Ramaha. Ramaya. Ramabhyam. Ramabhi. Ramaya. Ramabhyam. Ramabhyaha. Ramayaha. Ramabhyam. Ramabhyaha. Ramayaha. Ramayoho. Ramanam. Ramayam. Ramayoho. Ramashu. He Rame. He Rame. He Ramaha. Mati Shabdaha. Matihi. Mati. Matayaha. Matim. Mati. Matihi. Matya. Matibhyam. Matibihi. Matye. Matibhyam. Matibhyaha. Matyaha. Matibhyam. Matibhyaha. Matyaha. Matyoho. Matinam. Matyam. Matyoho. Matishu. Hemati. Hemati. Hematyaha.
धेनु शब्दः धेनुः धेनु धेनवः धेन्युं धेनु धेन्युः धेनव धेनुभ्यां धेनुभिः धेन्वै धेनुभ्यां धेनुभ्यः धेन्वः धेनुभ्यां धेनुभ्यः भ्यः धेन्वः धेन्वोः धेनूनां धेन्वा धेन्वां धेन्वोः धेनुषु हे धेनो हे धेनु हे धेनावः धेनावः नदी शब्दः नदी नद्यौ नद्यौ नद्यः नदम् नद्यौ नदीः नद्या नदीभ्यां नदीभिः नदौ नदीभ्यां नदीभ्यः नद्यः नदीभ्यां नदीभ्यः नद्याः नद्योः नदीनां नद्यां नद्योः नदीषु हे नदी हे नद्यौ हे नद्याः श्री शब्दः श्री श्रियौ स्त्री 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 हम्म शब्दः स्त्री शब्दः स्त्री स्त्रियौ स्त्रियाः स्त्रियं स्त्रियौ स्त्रियाः स्त्रिया स्त्रिभ्यां स्त्रिभिः स्त्रियौ स्त्रिभ्यां स्त्रिभ्यः स्त्रियः स्त्रिभ्यां स्त्रिभ्यः स्त्रियाः स्त्रियोः स्त्रीणां स्त्रियां स्त्रियोः स्त्रीषु हे स्त्री हे स्त्री हे स्त्रियो हे स्त्रियाः and the feminine form Shri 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 Shabda Srihi Sriyo Sriyaha Sriyam Sriyo Sriyaha Sriya Stribhyam Stribihi Stri Striye Stribhyam Stribhyaha Striyaha Stribhyam Striyaha
स्त्रिया स्त्रियाः स्त्रियो स्त्रीणां स्त्रियां स्त्रियोः स्त्रीषु हे स्त्रिये हे स्त्रियो हे स्त्रियाः फल शब्द फलम फले फलानि फलम फले फलानि फलेन फलाभ्यां फलेभ्यः फलत् फलाभ्यां फलेभ्यः फलस्य फलायोः फलानां फले फलयोः फलेषु हे फल हे फले हे फलानि हरि शब्द हरि वरीनि वरि वरि वरीनि वरीनि वरि वरीनि वरीनि वरीना वरि भरा वरीभ्यां वरीभिः वारीनि वरिणि वरीभ्यां वराभ्यः वरानः वरीभ्यां वरीभ्यः वरि वरि वरिणः वरिणोः वरिणां वरीनि वरिणोः वरीषु हे वरे हे वरीनि हे वरीनि हरि शब्द हरि दधीनि दधीनि हरि दधीनि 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 दधना दधाना दधाना दधीभ्यां दधीभिः दधने दधना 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 दधिभ्याम दधिभिः दधीभिः दधना दधीभ्यां दधीभिः दधने दधीभ्यां दधीभ्यः दधनाः दधीभ्यां दधीभ्यः दधनाः दधनोः दधनां दधनि दधनोः दधीषु हे दधने हे दधि हे दधीनि मधु शब्द मधु मधुनि मधुनि मधु मधुनि मधुनि मधुना मधुभ्यां मधुभिः मधुने मधुभ्यां मधुभ्यः मधुनः मधुभ्यां मधुभ्यः मधुनः मधुनोः मधुना मधुनि मधु मधुनो मधुनोः मधुषु हे मधु हे मधु हे मधु हे मधुनि सर्वनाम संज्ञानां शब्दानां रूपिणी सर्वनाम शब्दा सर्वनाम संज्ञकानां शब्दानां रूपाणि सर्व शब्द
सर्वः, सर्वौ, सर्वे, सर्वन, सर्वनाम, सर्वाम, सर्वौ, सर्वम। हम्म। सर्वम, सर्वम, सर्वौ, हम्म। सर्वान्, सर्वेण, सर्वाभ्यां, सर्वैः, सर्वस्मै। सर्वस्मै, सर्वाभ्यां, सर्वेभ्यः, सर्वस्मत्, सर्वाभ्यां, सर्वेभ्यः, सर्वस्य, सर्वयोः, सर्वेष, सर्वेणां, सर्वेषां। सर्वेषां, just now, सर्वस्मिन्, सर्वयोः, सर्वेषु, पूर्व शब्दः, पूर्वः, पूर्वौ, पूर्वे, पूर्वां, पूर्वौ, पूर्वान्, पूर्वेण, पूर्वाभ्यां, पूर्वाः, पूर्वैः। पूर्व, पूर्वै, पूर्वैः, हम्म। पूर्, आम, चतुर्थी विभक्ति, पूर्वस्मै, पूर्वाभ्यां, पूर्वाभ्यः, पूर्वेभ्यः। पूर्वेभ्यः, पूर्वेभ्यः, पूर्वस्मत्, पूर्वत्, पूर्वस्मात्। हम्म। पूर्वस्मत्, पूर्वत्, हम्म। पूर्वात्। पूर्वात्, पूर्वात्, पूर्वाभ्यां, पूर्वस्य, पूर्वयोः, हम्म। पूर्वेषां, पूर्वस्मिन्, पूर्वयोः, पूर्वेषु, हम्म। सर्व हम्म। शब्दः, This is Strilinga Sarva Shabda. That was masculine. This is feminine. अच्छा, All of you ladies. सर्व, सर्वे, Sarva. सर्व, सर्वा, सर्वे, सर्वाः, सर्वाणां, सर्वे, सर्वाः, सर्वयः, सर्वया, सर्वाभ्यां, सर्वभिः, सर्वसि, सर्वस्यै, सर्वाभ्यां, सर्वभ्यः, सर्वयः, स- Sarvasyaha. सर्वस्याः, सर्वभ्यां, सर्व्या, सर्वभ्यः, सर्वस्याः, सर्वयोः, सर्वसां, सर्वस्यां, सर्वयोः, सर्वासु, Hmm. इम शब्दः, थ, हो, हे, हम, हौ, हन, हेना, हाभ्यां, हे, खेः, Kaihi. कै, कैः, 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 Hmm. तस्मै, हाभ्यां, हेभ्यः,
तस्मत् ताभ्यां तेभ्यः तस्य को ता- तायोः कयो तायो केषां तस्मिन् तयोः केषु किं शब्दः कः के कः हम के कः क्या ताभ्यां तभिः कया तै- तस्- कया तस्यै ताभ्यां ताय ताभिः ताय ताभ्यां ताभिः तस्यै ताभ्यां ताभ्यः तस्यः ताभ्यां ताभ्यः तस्यै कस्यः तयोः तस्सां तस्यां तायोः अशु Very good. Now Viram Das, Makaranta Napumsaklinga. From here, Napumsaklinga starts out of Sarvanam. Yes, Prabhu. Makaranta, Napumsa, Kalinga, Sarvanam, Kim Shabdaha. Kim, Ki, Kani, Kani. Kani, Kim, Ki, Kani, Kina, Kabiyam, Kaihi, Kasmai, Kabiyam, Kebyaha, Kasmat, Kasmad, Kabiyam, Kebyaha, Kasya, Kayoho, Kesham, Kasmin, Kayoho, Keshu. Makaranta Pulinga, Sarvanam, Idham Shabdaha. Ayam, Emau, Imo. Imi, Imam, Imau, Iman, Iman. Anina, Iman. Man, Iman, Anina, Abiyam, Ebihi, Asmai, Ebiyam, Ebiyaha, Asmat, Asmad, Abhyam, Ebiyaha, Asya, Anayaha, Yoho, Esham, Asmin, Anayoho, Eshu. Makaranta Trilinga Sarvanam Idham Shabdaha. Iyam, Imi, Imaha, Imam, Imi, Imaha, Anaya, Abhyam, Abhihi, Asyai, Abhyam, Abhyaha, Asyaha, Abhyam, Abhyaha, Asyaha, Anayoho, Asam, Assam. Asyam, Asam, Asyam, Anayoho,
आशु मकरंत नपुंस कलिंग सर्वनाम इदम शब्दः इदम इमि इमानि इदम इमि इमानि अनेन अभ्यम एभिः अस्मै अभ्यम एभ्यः अस्मत् अस्मद् अभ्यम एभ्यः अस्य अनायोः एषम् अस्मिन् अनायोः एषु दकरन्त पुल्लिंग सर्वनाम तद शब्दः सः सः तौ ति तम तौ तन तान तन तेन ताभ्यम तैः तस्मै ताभ्यम तेभ्यः तस्मत् तस्मद् ताभ्यम तेभ्यः तस्य तायोः तेषाम् तस्मिन् तायोः तेषु दकरन्त स्त्रीलिंग सर्वनाम तद शब्दः सा ते तः तम ते तः तया ताभ्यम ताभिः तस्यै ताभ्यम ताभ्यः तस्यः ताभ्यम ताभ्यः तस्यः तायोः तासम् तस्यं तायोः तासु दकरन्त नपुंस कलिंग सर्वनाम तद शब्दः तत् तद ते तानि तत् तद ते तानि तेन ताभ्यम तैः तस्मै ताभ्यम तेभ्यः तस्मत् तस्मद् ताभ्यम तेभ्यः तस्य तायोः तेषाम् तस्मिन् तायोः तेषु दकरन्त पुल्लिंग सर्वनाम इदम शब्दः एतत् शब्दः एतत् दिए प्रभु एतद् एषः एतौ एति एतम् एतौ एतन् एतेन एताभ्यम एतैः एतस्मै एताभ्यम एतेभ्यः एतस्मत् एतस्मद् एताभ्यम एतेभ्यः एतस्य एतायोः एतेषाम् एतस्मिन् एतायोः एतेषु दकरन्त स्त्रीलिंग सर्वनाम एतद् शब्दः एषा एते एतः एतम् एते एतः एतयाम् एतया एताभ्यम एताभिः एतस्यै एताभ्यम एताभ्यः
एतस्याः एताभ्याम् एताभ्यः एतस्याः एतयोः एतासाम् एतस्याम् एतयोः एतासु दकारान्त नपुंसकलिङ्ग सर्वनाम एतद् शब्दः एतत् एतद् एति एतानि एतत् एतद् एते एतानि एतेन एताभ्याम् एतैः एतस्मै एताभ्याम् एतेभ्यः एतस्मत् एतस्मद् एताभ्याम् एतेभ्यः एतस्य एतयोः एतेषाम् एतस्मिन् एतयोः एतेषु दकारान्त स्त्रीलिंग सर्वनाम अस्मद् शब्दः अहम् अवम् वयम् मम मा अवम् नौ अस्मन् नः मया अवाभ्याम् अस्माभिः अहायम् मह्यम यस प्रभु थैंक यू मयम् मे अवाभ्याम् नौ अस्माभ्याम् नः I will read. दकारान्तः स्त्रीलिंगः सर्वनाम अस्मद् शब्दः अहम् आवाम वयम माम आवाम अस्मान् मा नौ नः मया आवाभ्याम् अस्माभिः मह्यम् आवाभ्याम् अस्मभ्यम् मे नौ नः मत् आवाभ्याम् अस्मत् मम आवयोः अस्माकं मे नौ नः मयि आवयोः अस्मासु दकारान्तः स्त्रीलिंगः सर्वनाम युष्मद् शब्दः त्वं युवां यूयं त्वां युवां युष्मान् त्वा वां वः त्वया युवाभ्यां युष्माभिः तुभ्यं युवाभ्यां युष्मभ्यं ते वां वः त्वत् युवाभ्यां युष्मत् तव युवयोः युष्माकं त्वयि युवयोः युष्मासु तकारान्त पुल्लिंगः सर्वनाम भवत् शब्दः भवान् भवन्तौ भवन्तः भवन्तं भवन्तौ भवतः भवता भवद्भ्यां भवद्भिः भवते भवद्भ्यां भवद्भ्यः भवतः भवद्भ्यां भवद्भ्यः भवतः भवतोः भवतां भवती भवतोः भवत्सु Now the dhatu rupani bhusatayam bhavati bhavatah bhavanti bhavasi bhavatah bhavatha bhavami
भवावः भवामः लट् लकारः। लोट् लकारः भवतु भवतात् भवतां भवन्तु भव भवता भवतं भवत भवानि भवाव भवाम अभवत् अभवताम् अभवन् अभवः अभवतम् अभवत अभवम् अभवाव अभवाम भवेत् भवेताम् भवेयुः भवेः भवेतं भवेत भवेयं भवेव भवेम भविष्यति भविष्यतः भविष्यन्ति भविष्यसि भविष्यतः भविष्यथ भविष्यामि भविष्यावः भविष्यामः लृङ् लकारः अभविष्यत् अभविष्यताम् अभविष्यन् अभविष्यः अभविष्यतम् अभविष्यत अभविष्यम् अभविष्याव अभविष्याम then अस् भुवि लट् लकारः अस्ति सः सन्ति असि स्थः स्थ अस्मि स्वः स्मः लोट् लकारः अस्तु स्तात् स्तां सन्तु एधि स्तात् स्तं स्त असानि असाव असाम लङ् लकारः आसीत् आस्ताम् आसन् आसीः आस्तम् आस्त आसम् आस्व आस्म विधिलिंग लकार स्यात् स्याताम् स्युः स्याः स्यातम् स्यात् स्याम स्याव स्याम डुक्री करणे लट् लकारः करोति कुरुतः कुर्वन्ति करोषि कुरुतः कुरुथ करोमि कुर्वः कुर्मः लोट् लकारः करोतु कुरुतात् कुरुतां कुर्वन्तु कुरु कुरुतात् कुरुतं कुरुत करवाणि करवाव करवाम लङ् लकारः अकरोत् अकुरुताम् अकुर्वन् अकरोः अकुरुतम् अकुरुत अकरवम् अकूर्व अकूर्म विधिलिंग लकारः कुर्यात् कुर्याताम् कुर्युः कुर्याः कुर्यातम् कुर्यात कुर्याम कुर्याव कुर्याम लिट् लकारः करिष्यति करिष्यतः करिष्यन्ति करिष्यसि करिष्यथः करिष्यत करिष्यामि करिष्यावः करिष्यामः लृङ् लकारः अकरिष्यत् अकरिष्यताम् अकरिष्यन् अकरिष्यः अकरिष्यतम् अकरिष्यत अकरिष्यम् अकरिष्याव अकरिष्याम दुदाए दाने लट् लकारः ददाति दत्तः ददति ददासि दत्थः दत्थ ददामि दद्वः दद्मः लोट् लकारः ददातु दत्तात् दत्तां ददतु देहि दत्तात् दत्तं दत्त ददानि ददाव ददाम लङ् लकारः अददात् अदत्ताम् अददुः अददाः अदत्तम् अदत्त अदताम् अदद्व अदद्म विधिलिंग लकारः दद्यात् दद्याताम् दद्युः दद्याः दद्यातम् दद्यात दद्याम् दद्याव दद्याम लिट् लकारः दास्यति दास्यतः दास्यन्ति दास्यसि दास्यथः दास्यथ दास्यामि दास्यावः दास्यामः लृङ् लकारः
अदास्यत, अदास्यताम, अदास्यन, अदास्यः, अदास्यतम, अदास्यत, अदास्यम, अदास्याव, अदास्याम। ज्ञा अवबोधने लट लकार जानाति, जानीतः, जानन्ति, जानासि, जानीथः, जानीथ, जानामि, जानीवः, जानीमः। लोट लकार जानातु, जानीतात, जानीताम, जानन्तु, जानीहि, जानीतात, जानीतम, जानीत, जानानि, जानाव, जानाम। लंग लकार अजानात, अजानीताम, अजानन, अजानाः, अजानीतम, अजानीत, अजानाम, अजानीव, अजानीम। विदलिंग लकार जानीयात, जानीयाताम, जानीयुः, जानीयाः, जानीयातम, जानीयात, जानीयाम, जानीयाव, जानीयाम। लिट लकार ज्ञास्यति, ज्ञास्यतः, ज्ञास्यन्ति, ज्ञास्यसि, ज्ञास्यतः, ज्ञास्यथ, ज्ञास्यामि, ज्ञास्यावः, ज्ञास्यामः। लिंग लकार अज्ञास्यत, अज्ञास्यताम, अज्ञास्यन्, अज्ञास्यः, अज्ञास्यतम, अज्ञास्यत, अज्ञास्यम, अज्ञास्याव, अज्ञास्याम। लिट लकार जागृनिद्राक्षय जागर्ति, जागृतः, जाग्रति, जागर्सि, जागृतः, जागृथ, जागर्मि, जागृवः, जागृमः। लोट लकार जागर्तु, जागृतात, जागृताम, जाग्रतु, जागृहि, जागृतात, जागृतम, जागृत, जागराणि, जागराव, जागराम। लंग लकार अजागः, अजागृताम, अजागरुः, अजागः, अजागृतम, अजागृत, अजागरम, अजागृव, अजागृम। विधिलिंग लकार जागृयात, जागृयाताम, जागृयुः, जागृयाः, जागृयातम, जागृयात, जागृयाम, जागृयाव, जागृयाम। लिट लकार जागरिष्यति, जागरिष्यतः, जागरिष्यन्ति, जागरिष्यसि, जागरिष्यतः, जागरिष्यथ, जागरिष्यामि, जागरिष्यावः, जागरिष्यामः। रिंग लकार अजागरिष्यत, अजागरिष्यतम, अजागरिष्यन्, अजागरिष्यः, अजागरिष्यतम, अजागरिष्यत, अजागरिष्यम, अजागरिष्याव, अजागरिष्याम। The rest we will read tomorrow. Okay. Hare Krishna. Yes, Prabhu. Thank you very Hare much. Krishna. Thank you very much. Hare Krishna. So everybody practice these things more and more and more. Okay. So that Yes, this, Prabhu. yeah, at some point it will be all recited by hearted. So that is important. Yes, And Prabhu. then we will practice maybe another 5 days, and then we will start Bhagavad Gita again. Huh? Yes, So Prabhu. utilize this 5 days properly in recitation, because later on I will not revise these things. You have to Yes, do Prabhu. by yourself. So now I am helping to pronounce, and you have to practice the rest at home. Hare Krishna. Hare Krishna. Thank you very much, Prabhu. Hare Krishna. Hari Bol.